स्तोत्रं पूजा विधानं च मंत्रं च सर्वकामदं तप्तकाञ्चनवर्णाभां ज्वलन्तीं ब्रह्मतेजसा ग्रीष्ममध्याह्नमार्तण्डसहस्रसंमितप्रभाम् ईषद्धास्य प्रसन्नास्यां रत्नभूषणभूषितां वह्निशुद्धां शुकाधानां भक्तानुग्रहविग्रहां सुखदां मुक्तिदां शान्तां कान्तां च जगतां विधेहि सर्वसम्पत्स्वरूपां च प्रदात्रीं सर्वसंपदां वेदाधिष्ठातृदेवीं च वेदशास्त्रस्वरूपिणीं वेदबीजस्वरूपां च भजेतां वेदमातरं ध्यात्वा ध्यानेन नैवेद्यं दत्त्वा पाणिं स्वमूर्धनि पुनर्ध्यात्वा घटे भक्त्या देवी माहायेद्व्रति देवी मावाहयेद्व्रति दत्त्वा षोडशोपचारं वेदोक्तं मन्त्रपूर्वकं सम्पूज्य स्तुत्वा प्रणमे देवदेवीं विधानतः आसनं पाद्यमर्घ्यं च स्नानीयं चानुलेपनं धूपं दीपं च नैवेद्यं ताम्बूलं शीतलं जलं वसनं भूषणं माल्यं गन्धमाचमणीयकं मनोहरं सुतल्पं च देयान्येतानि षोडश दारुसारविकारं च हेमादिनिर्मितं च वा देवाधारं पुण्यदं च मया तुभ्यं निवेदितं तीर्थोदकं च पाद्यं च पुण्यदं प्रीतिदं महत् पूजाङ्गभूतं शुद्धं च मया तुभ्यं निवेदितं पवित्ररूपमर्घ्यं च दूर्वापुष्पदलान्वितं पुण्यदं शङ्कतोयाक् मया तुभ्यं निवेदितं सुगन्धं गन्धतोयं च स्नेहं सौगन्धकारकं मया निवेदितं भक्त्या स्नानीयं प्रतिगृह्यतां गन्धद्रव्योद्भवं पुण्यं प्रीतिदं दिव्यगन्धदम् मया निवेदितं भक्त्या गन्धतोऽयं तवाम्बिके सर्वमङ्गलरूपं च सर्वं च मङ्गलप्रदं पुण्यदं च सुधूपं तं गृहाण परमेश्वरीं सुगन्धयुक्तं सुखदं मया तोभ्यं निवेदितम् जगतां दर्शनार्थाय प्रदीपं दीप्तिकारकम् अन्धकारध्वसबीजं मया तुभ्यं निवेदितं तुष्टिदं पुष्टिदं चैव प्रीतिदं शुद्विनाशनं पुण्यदं स्वादुरूपं च नैवेद्यं प्रतिगृह्यतां ताम्बूलप्रवरं रम्यं कर्पूरादिसुवासितं तुष्टिदं पुष्टिदं चैव मया तुभ्यं निवेदितं
सुशीतलं भारिशीतं पिपासानाशकारणं जगतां जीवनरूपं च जीवनं प्रति गृह्यतां देहशोभास्वरूपं च सभाशोभाविवर्धनम् कार्पासजं च कृमिजं वसनं प्रति गृह्यतां काञ्चनादिविनिर्माणं श्रीकरं श्रीयुतं सदा सुखदं पुण्यदं रत्नभूषणं प्रति गृह्यतां नानावृक्षसमुद्भूतं नानारूपसमन्वितं फलस्वरूपं फलदं फलं च प्रति गृह्यतां सर्वमङ्गलरूपं च सर्वमङ्गलमङ्गलं नानापुष्पविनिर्माणं बहुशोभासमन्वितं प्रीतिदं पुण्यदं चैव माल्यं च प्रति गृह्यतां पुण्यदं च सुगन्धाढ्यं गन्धं च देवी गृह्यतां सिन्दूरं च भरं रम्यं फलशोभाविवर्धनं भूषणानां च प्रवरं सिन्दूरं प्रति गृह्यतां विशुद्धं ग्रन्थिसंयुक्तं पुण्यसूत्रविनिर्मितं पवित्रं वेदमन्त्रेण यज्ञसूत्रं च गृह्यतां द्रव्यान्येतानि मूलेन दत्त्वा स्तोत्रं पठे सुधीः ततो विप्रायभक्त्या च प्रतिदद्याच्च दक्षिणां सावित्री ते चतुर्थ्यन्तं वह्निजायन्तमेव च लक्ष्मीमाया कामपूर्वं मन्त्रमष्टाक्षरं विदुः माद्यन्दिनोक्तं स्तोत्रं च सर्वकामफलप्रदं विप्रजीवनरूपं च निबोधकथयामि ते कृष्णेन दत्तां सावित्रीं गोलोके ब्रह्मणे पुरा नायाति सा तेन सार्धं ब्रह्मलोके च नारद ब्रह्मा कृष्णाज्ञया भक्त्या तुष्टावेदमातरं तदा सा परितुष्टा च ब्रह्माणं च कमीपतिं ब्रह्मोवाच सच्चिदानन्दरूपे त्वं मूलप्रकृतिरूपिणी हिरण्यगर्भरूपे त्वं प्रसन्ना भव सुन्दरि तेजस्वरूपे परमे परमानन्दरूपिणी द्विजातीनां जातिरूपे प्रसन्ना भव सुन्दरि नित्ये नित्यप्रिये देवी नित्यानन्दस्वरूपिणी सर्वमङ्गलरूपे च प्रसन्ना भव सुन्दरी